अध्याय 10 श्लोक संख्या 8। श्री भगवान उवाच अहं सर्वस्य प्रभवो मत्ता सर्वा प्रवर्तते श्रीमत्वा वदन्ते मां भूतभावा समन्वता अहं सर्वस्य प्रभवो मत्ता सर्वा प्रवर्तते श्रीमत्वा वदन्ते मां भूतभावा समन्वता अहं सर्वस्य प्रभवो मत्ता सर्वा प्रवर्तते अहं सर्वस्य प्रभवो मत्ता सर्वा प्रवर्तते इति मत्वा भजन्ते मां भूतभाव समन्विता मत्वा भजन्ते मां भूतभाव समन्विता मच्चित्ता मद्गता प्राणा मोदयन्त परस्परम् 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 कथयन्तश्च मां नित्यां तुष्यन्ति चरमन्तिता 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 तेषां ततयुक्तानां भजतां प्रीतिपूर्वकां तेषां ततयुक्तानां भजतां प्रीतिपूर्वकां ददामि बुद्धियोगं तं येन मामुपयन्ति ते ददामि बुद्धियोगं तं येन मामुपयन्ति ते तेषामेवानुकम्पार्थं